वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः अयि सबलमुरारे पाणिजानुप्रजारै किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणगञ मञ्जुमञ्जीरशिञ्जा श्रवणकुगभाजौ चेरदुच्छायुवेग मृदु मृदु विघसन्दमिषल् दन्दवन्दौ वदनपदिदकेशौ दृश्यपादक्षेशौ भुजगितकरान्दव्यालगल्कङ्गणाङ्गौ मदिमहरदमुच्छे पश्यतां विश्वनॄणाम् अनुसरदि जनौखे कौतुकं व्याकुलाक्षे किमपि कृद व्याहसन्दो द्रवन्दो वलिदवदनपद्मं पृष्ठदा दत्तदृष्टि किमिव न विदधा कौतुकं द्रुतके दिशुपदं दावुत्थितौ लिप्तपङ्गौ दिविमुनिभिरभङ्गै सस्मिदं वन्द्यमानौ द्रुतमथजननीभ्यं सानुकम्बं गृहीतौ मुहुरभिपरिरब्धौ राकुबं चुम्बिदौ श्रुतकुजपरमङ्गे धारयन्दे देभवन्दम् तर्यला मदियशोदा स्थन्यदा धन्यधन्या कापड़ा पश्वमध्य मुक्धः आसांगुर्यंदे जैसन्यमुगूला खृद्यं बीच्छ वक्तम्यः खर्षा तदन चरनचारी दार्यगै सागमारा निलया दधिशु बालचापल्यशाली भवन सुगविलान् वत्सञ्चानुधावन् कथमभि कृतहासै गोपकैर्वारिदो भू हलधरसहितं यत्र यत्रोपयादो विवश परिदनेत्रा गोप्या विगलितगृहकृत्या മുരഹരമുഹുരത്യന്താകുലാ നിത്യമാസൻ പ്രതി